कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। ॐ नमो भगवते वासुदेवाय। श्रीमद्भागवते अष्टमस्कन्धे अथ चतुर्विंशोऽध्यायः। राजोवाच भगवश्रोतुमिच्छामि हरेरद्भुतकर्मणः अवतारकथामाद्यां मायामत्स्यविडम्बनं यदर्थं मदधाद्रूपं मात्स्यं लोकजुगुप्सितं तमप्रकृतिदुर्मर्षं कर्मग्रस्त इवेश्वरः एतन्नो भगवन् सर्वं यथावद्वक्तुमर्हसि उत्तमश्लोकचरितं सर्वलोकसुखावहम्। सूत उवाच इत्युक्तो विष्णुरातेन भगवान् वादरायणिः उवाच चरितं विष्णोर्मत्स्यरूपेण यत्कृतं। श्रीशुक उवाच गोविप्रशुरसाधूनां छन्दसामपि चेश्वरः रक्षामिच्छंस्तनूर्धत्ते धर्मस्यार्थस्य चैव हि उच्चावचेषु भूतेषु चरन्वायुरिवेश्वरः नोच्चावचत्वं भजते निर्गुणत्वाधियो गुणैः आसीदतीतकल्पान्ते ब्राह्मो नैमत्तिको लयः समुद्रोपप्लुतास्तत्र लोका भूरादयो नृप कालेनागतनिद्रस्य धातुशिशैशोर्वली मुखतो निःश्रतान् वेदान् हयग्रीवोऽन्तिके हरत् ज्ञात्वा तद्दानवेन्द्रस्य हयग्रीवस्य चेष्टितं दधार सफरीरूपं भगवान् हरिरीश्वरः। तत्र राजर्षि कश्चिन् नाम्ना सत्यव्रतो महान् नारायणपरोतप्यत् तपःस सलिलासनः योषावस्मिन् महाकल्पे तनयः स विवस्वतः शार्दूलेव इति ख्यातो मनुत्वे हरिणार्पितः एकदा कृतमालायां कुर्वतो जलतर्पणं तस्याञ्जल्युदके काचित् सफर्येकाभ्यपद्यत सत्यव्रतोञ्जलिनिगतां सहतो येन भारत उत्ससर्ज नदीतो ये शफरीं द्रविणेश्वरः तमाह शातिकरुणं महाकारुणिकं नृपं यादुभ्यो ज्ञातिघातिभ्यो दीनां मां दीनवत्सल कथं विशससे राजन् भीतामस्मिन् सरिज्जले तमात्मनोऽनुग्रहार्थं प्रीत्या मत्स्यवपुर्धरम् अजानन् रक्षणार्थाय सफर्या स मनोदधे तस्यादीनतरं वाक्यम् आश्रुत्य स महीपतिः कलशाप्सु निधायैनां दयालुर्निन्याश्रमं सा तु तत्रैकरात्रेण वर्धमाना कमण्डलौ अलब्ध्वात्मावकाशं वा इदमाह महीपतिं नाहं कमण्डलौ अस्मिन् कृच्छं वत्सुमिहोत्सहे कल्पयौकः सुविपुलं यत्राहं निवसे सुखं स येनां तत आदाय न्यधादोदञ्चनोदके तत्र क्षिप्त्वा मुहूर्तेन हस्तत्रयमवर्धत न मयेतदलं राजन् सुखं वस्तु मुदञ्चनं प्रथु देहि पदं मह्यं यत्त्वाहं शरणं गता ततो आदाय सा राज्ञा क्षिप्ता राजन् सरोवरे तदा वृत्त्यात्मनाशोऽयं महामीनोन्ववर्धत नैतन्मे स्वस्तये राजन् उदकं सलिलौकशः निदेहि रक्षायोगेन हृदे मामविदाशिनी इत्युक्तशोणयन्मत्स्यं तत्र तत्राविदाशिनी जलाशये शमितं तं समुद्रे प्राक्षिपयशं क्षिप्यमाणस्तमाहेदम् इह मां मकरादयः अदन्त्यन्तिबलावीर मां नेहोस्त्रष्टुमर्हसि एवं विमोहितस्तेन वदतावलगुभारतीं तमाह को भवान्यस्मान् मत्स्यरूपेण मोहयन् नैवं वीर्यो जलचरो दृष्टोऽस्माभिश्रुतोऽपि च यो भवान् योजनशतम् अन्नाविव्यानशेषरः नूनत्वं भगवान् साक्षात् हरिर्नारायणो व्ययः अनुग्रहाय भूतानां
धत्से रूपं जलौकशां नमस्ते पुरुषश्रेष्ठ स्थित्युत्पत्त्यप्ययेश्वर भक्तानां न प्रपन्नानां मुख्यो यात्मगतिर्विभो सर्वे लीलावतारास्ते भूतानां भूतिहेतवः ज्ञातुमिच्छाम्यदो रूपं यदर्थं भवता धृतं न ते रविन्दाक्षपदोपसर्पणं मृषा भवेत् सर्वसुहृत्प्रियात्मनः यथेतरेषां पृथगात्मनां शताम् अदीदृशो यद्वपुरद्भुतं हि नः। श्रीशुक उवाच इति ब्रुवाणं नृपतिं जगत्पतिः सत्यव्रतं मत्स्यवपुर्युगक्षये विहर्तु कामप्रलयार्णवे ब्रवीत् चिकीर्षुरेकान्तजनप्रियप्रियं श्रीभगवान् उवाच सप्तमेद्यतनाद्बूढम् अहन्येत्तदरिन्दम निमङ्क्षत्यप्ययाम्बोधौ त्रैलोक्यं भूर्भुवादिकं त्रिलोक्यां लीयमानायां संवर्तां भशिवै तदा उपस्थास्यति नौकाचित् विशाला त्वां मयेरिता त्वं तावदौषधी सर्वा बीजान्युच्चावचानि च सप्तर्षिभिः परिवृतः सर्वशक्तोपबृंहितः आरुह्य बृहतीं नावं विचरिष्यस्य विक्लवः एकार्णवे निरालोके ऋषीणामेव वर्चसा दोधूयमानां तां नावं समीरेण वलीयसा उपस्थितस्य मे शृङ्गे निवद्नीहि महाहिना अहं त्वां ऋषभीशाकं सहनावमुदन्वति विकर्षन् विचरिष्यामि यावद्ब्राह्मी निशा प्रभो मदीयं महिमानं च परं ब्रह्मेति शब्दितं वेस्तस्यनुगृहीतं मे सम्प्रश्नैर्विवृतं हृदि इत्थमादिश्य राजानं हरिरन्तरधीयत सोऽन्वेक्षत तं कालं यं हृषीकेश आदिशत् आस्तीर्यदर्भान् प्राक्कूलान् राजर्षि प्रागुदन्मुखः निशशात हरे पादौ चिन्तयन् मत्स्यरूपिणः ततः समुद्र उद्वेलः सर्वतः प्लावयन् महीं वर्धमानो महामेघे वर्षद्भिः समदृश्यत ध्यायन् भगवद आदेशं ददर्शे नावमागतां तामारुरोह विप्रेन्द्रैरादायौषधिविरुदः तमूचुर्मुनय प्रीता राजन् ध्यायस्व केशवं स वै न सङ्कटादस्मात् दविता संविधास्यति सोऽनुध्यातस्ततो राज्ञा प्रादुराशीन्महार्णवे एकसङ्गधरो मत्स्यो हैमो नियुतयोजनः निवद्य नावं तस्सङ्गे यथोक्तो हरिणा पुरा वरत्रेणाहिना तुष्टावमधुसूदनं राजोवाच अनाद्यविद्योपहतात्मसंविद स्तन्मूलसंसारपरिश्रमातुरा यदच्छयेहोपशतायमाप्नुयुर्विमुक्तिदो न परमो गुरुर्भवान् जनो बुधोऽयं निजकर्मबन्धनः सुखेच्छया कर्म समीहते सुखं यत्सेवया तां विधनोत्यसन्मतिं ग्रन्थिं स विद्याहृदयं स नो गुरुः यत्सेवयाग्नेरिव रुद्ररोदनं पुमान् विजय्यान्मलमात्मनस्तमः भजेत वर्णं निजमेष सोऽव्ययो भूयात् स ईश परमो गुरुर्गुरुः न यत्प्रसादायुतभागलेशम् अन्ये च देवा गुरवो जना स्वयं कर्तुं समेता प्रभवन्ति पुंसस्तमीश्वरं त्वां शरणं प्रपद्ये अचक्षुरन्धस्य यथा ग्रणीकृतस्तथा जनस्या विदुषो बुधो गुरुः त्वमर्कदक् सर्वदशां समीक्षणो व्रतो गुरुर्न स्वगतिं बुभुत्सताम् जनो जनस्यादिशते सतीं मतिं यया प्रपद्ये तदुरत्ययं तमः
त्वं त्वव्ययं ज्ञानममोघमञ्जसा प्रपद्यते येन जनो निजं पदं त्वं सर्वलोकस्य सुहृत्प्रियेश्वरो यात्मा गुरुर्ज्ञानमभीष्टसिद्धिः तथापि लोको न भवन्तमन्दधीर्जानाति सन्तं हृदिबद्धकामः तं त्वामहं देववरं वरेण्यं प्रपद्य ईशं प्रतिबोधनाय छिन्द्यर्थदीपैर्भगवन् वचोभिर्ग्रथीन् हृदयान् विवणुष्वमूकः। श्रीशुक उवाच इक्तवन्तं नृपतिं भगवान् आदिपुरुषः मत्स्यरूपी महाम्बोधौ विहरंस्तत्त्वमब्रवीत् पुराणसंहितां दिव्यां साङ्ख्ययोगक्रियावतीं सत्यव्रतस्य राजर्षिरात्मगुह्यमशेषतः अश्रौषीदृशविशाकम् आत्मतत्त्वमसंशयं नाव्यासीनो भगवता प्रोक्तं ब्रह्म सनातनम् अतीतप्रलयापाय उत्थिताय सवेधसे हत्वासुरं हयग्रीवं वेदान् प्रत्याधरधरिः शतो सत्यव्रतो राजा ज्ञानविज्ञानसंयुतः विष्णुप्रसादात् कल्पेऽस्मिन् आसीद्वैवस्वतो मनुः सत्यव्रतस्य राजर्षिर्मायामत्स्यस्य साङ्गृणः संवादं महदाख्यानं श्रुत्वा मुच्येत कल्विषात् अवतार हरेर्योऽयं कीर्तयेदन्वहं नरः सङ्कल्पास्तस्य सिद्ध्यन्ति सौयाति परमां गतिं प्रलयपयसि धातु सुप्तशक्तेर्मुखेभ्यः श्रुतिगणमपनीतं प्रत्युपादत्तहत्वा दितिजमकथयद्यो ब्रह्मसत्यव्रतानां तमहमखिलहेतुं जीयमीनं नतोऽस्मि। जय जय स्वस्ति। श्रीमद्भागवते महापुराणे वैयासिक्याम् अष्टादशसाहस्र्यां पारमहंस्यां संहितायाम् अष्टमस्कन्धे मत्स्यावतारचरितानुवर्णनं नाम चतुर्विंशोऽध्यायः। श्रीबालकृष्णचरणार्पणमस्तु। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। श्रीगोविन्दाय नमो